श्रीनारायण हृदयस्तोत्रम्। अस्य श्रीनारायण हृदयस्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणायेति कीलकम्। श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिम्। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुम्। तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। अथ मूलाष्टकम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वैद्यो विद्या नारायणः परः विश्वन्नारायणः साक्षान्नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजश्चन्द्रो नारायणो महः वह्निर्नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायण उपास्य स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते।